दारिद्र्यदहनगणपतिस्तोत्रं गजाननं भूतगणादिसेवितं कपित्थजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणम् मि विघ्नेश्वरपादपङ्कजम् सुवर्णवर्णसुन्दरं शितैकदन्तबन्धुरम् गृहीतपाशमङ्कुशं परप्रधा चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्धुराननः किरीटहारकुण्डलं प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणं प्रशोभिताङ्ग्रियष्टकम् प्रभात सरत्न हे मनूपुरप्रशोभिताङ्ग्रिपङ्कजम् सुवर्णदण्डमण्डित प्रचण्डचारुचामरम् गृहप्रदेन्दुसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरस्वरूपिणं भजे गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतम् दर्शने चया समार्पितं पराम्बया निरन्तरं सुरासुरैः सुपुत्रवामलोचनैः महामखेष्ठकर्मनु स्मृतं भजामितुन्दिलम् मदौहलुब्धचलालिमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकम् प्रमोदकर्णचालकम् अनन्यभक्तिमाननं प्रचण्डमुक्तिदायकम् नमामि नित्यमादरेण वक्रतुण्डनायकम् न वक्रतुण्डनायकम् चमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदम् स्तोत्रं अजस्रमादरात् पुत्री कलत्रस्वजनेषु मैत्री पुमान् भवेद् एकदन्तवरप्रसादा गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः